सर्वेभ्यो नमो नमः। भवतां सर्वेषां स्वागतं करोमि। आगच्छन्तु। अद्य वयं जानीमः ट्रेडिशनल एम ऑफ एजुकेशन, शिक्षायाः पारंपरिकम् उद्देश्यम् इत्यत्र मोक्षप्राप्तिः वा मोक्षप्राप्ति उद्देश्यम् इत्यस्मिन् विषये। भवन्तः प्रायः जानीयुः चत्वारः पुरुषार्थाः वर्तन्ते वा पुरुषार्थचतुष्टयम् इति। धर्मः, अर्थः, कामः, मोक्षश्च। एतेषु पुरुषार्थेषु परमपुरुषार्थः कः? परमपुरुषार्थः भवति मोक्षः। तर्हि शिक्षायाः पारंपरिकम् उद्देश्यं यत् वर्तते, एतेषु उद्देश्येषु मोक्षप्राप्त्यात्मकम् उद्देश्यम् एकं परमम् उद्देश्यं भवति। कुत्र? प्राचीन भारतीय शिक्षा प्रणाल्यां, पारंपरिक शिक्षायां, वैदिक कालीन शिक्षा व्यवस्थायां मुख्यम उद्देश्यम किमासीत्? मोक्षप्राप्तिः। तर्हि आगच्छन्तु। मोक्षप्राप्ति विषये विविधेषु शास्त्रेषु किं किम् उक्तमस्ति? अस्माकं प्रायः सर्वाणि भारतीय शास्त्राणि मोक्ष विषये बहु किमपि वदन्ति। अत्र ईशावास्योपनिषद् वदति विद्ययामृतमश्नुते। विद्या द्वारा, विद्या माध्यमेन अमृतत्व प्राप्तिः। शिक्षा नाम विद्या, शिक्षा नाम ज्ञानम् इति अस्माकं पारंपरिक शास्त्रेषु वर्णनम् अस्ति। तर्हि अत्र उद्देश्यं किं? विद्ययामृतमश्नुते। कुत्र उक्तमस्ति? ईशावास्योपनिषदे। अर्थात विद्या द्वारा अमृत तत्वस्य प्राप्तिः। अमृत तत्वं नाम मोक्ष प्राप्तिः, मुक्तिः इति अस्माभिः ज्ञातव्यम्। पुनश्च किमस्ति? सा विद्या या विमुक्तये। कुत्र उल्लेखः अस्ति? जानन्ति वा? एषा उक्तिः विष्णुपुराणे वर्तते, विष्णुपुराणे प्राप्यते। 1941 प्रथमांशस्य 49तमे अध्याये 41तमे श्लोके एषा उक्तिः प्राप्यते। संपूर्णं वाक्यम् एतादृशमस्ति। तत्कर्म यन्नबन्धाय सा विद्या या विमुक्तये। तत्कर्म, तदेव कर्म अस्ति यत् न बन्धाय, यत् बन्धनस्य कारणं नास्ति, तदेव कर्म। एवमेव विद्या का अस्ति? सा विद्या या विमुक्तये। सा एव विद्या वर्तते या मुक्तिं प्रददाति, मोक्षं प्रयच्छति इति कुत्र उल्लिखितमस्ति? विष्णुपुराणे उल्लिखितं वर्तते। क्लियर? ओके। पुनः सर्वेषाम् आस्तिकदर्शनानाम् उद्देश्यं मोक्षप्राप्तिः। आस्तिकदर्शनानि जानन्ति? सांख्यदर्शनं, योगदर्शनं, न्यायदर्शनं, वैशेषिकदर्शनं, मीमांसादर्शनं, पूर्वमीमांसा इति। एवमेव वेदांत दर्शनम, उत्तर मीमांसा,
षड् आस्तिकदर्शनानि सन्ति। तर्हि एतेषां सर्वेषाम् आस्तिकदर्शनानाम् उद्देश्यं मोक्षप्राप्तिः। एतानि दर्शनानि अपि मोक्षप्राप्तिविषये वदन्ति। विविधेषु दर्शनेषु मोक्षस्य भिन्न भिन्न नामानि सन्ति। कैवल्यम्, अपवर्गः, निःश्रेयसः, मुक्तिः, विमुक्तिः, आत्मसाक्षात्कारः इति एवं प्रकारेण नामानि वर्तन्ते। मोक्षस्य पर्यायपदानि वर्तन्ते। तर्हि एतेषां सर्वेषाम् आस्तिकदर्शनानां सांख्ययोगादीनां षड् आस्तिकदर्शनानाम् उद्देश्यं मोक्षप्राप्तिः इति। तथैव नास्तिकदर्शनानि अपि वदन्ति शिक्षायाः उद्देश्यं मोक्षप्राप्तिः। परन्तु एतानि दर्शनानि स्वसिद्धान्तानामनुसारं तत्त्वानि उपस्थापयन्ति, विषयान् वर्णयन्ति। तर्हि नास्तिकदर्शनानि कानि? बौद्धदर्शनं, जैनदर्शनम् एवमेव चार्वाकदर्शनम् इति त्रीणि नास्तिकदर्शनानि भवन्ति। बौद्धदर्शनं वदति निर्वाणप्राप्तिः, जैनदर्शनं वदति मुक्तिः, एवमेव चार्वाकदर्शनमपि वदति मोक्षप्राप्तिः, अपवर्गः, मरणमेव अपवर्गः इति चार्वाकदर्शनम्। तर्हि अस्माभिः दृष्टम् अत्र सर्वेषाम् आस्तिकदर्शनानाम् उद्देश्यं मोक्षप्राप्तिः, एवमेव सर्वेषां नास्तिकदर्शनानामपि उद्देश्यं भवति मोक्षप्राप्तिः। एवमेव अस्माकम् इतिहासग्रन्थेषु, विविधेषु पुराणेषु, काव्यनाटकादिषु अपि शिक्षायाः उद्देश्यं मोक्षप्राप्तिः इति प्रतिपादितं वर्तते। श्रीमद्भगवद्गीतायामपि भगवान् श्रीकृष्णः वदति, किं वदति? ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति। ज्ञानं लब्ध्वा, ज्ञानप्राप्तेः समनन्तरमेव किं भवति? परां शान्तिम् अचिरेण अधिगच्छति, परमां शान्तिं प्राप्नोति, मोक्षं प्राप्नोति, परमं पदं प्राप्नोति। कः? मनुष्यः। मनुष्यः ज्ञानसम्पन्नः सन् प्रभूतं ज्ञानं सम्प्राप्य अन्तिमे किं प्राप्नोति? शान्तिं प्राप्नोति, परमं पदं प्राप्नोति। भगवति सः जनः, सः मनुष्यः लीनः भवति। तर्हि गीतायाम् एवं प्रकारेण अन्यानि बहूनि पद्यानि वर्तन्ते, बहवः श्लोकाः सन्ति। श्रीमद्भगवद्गीतायां शिक्षादर्शनम् इति यदा वयं पठिष्यामः तदानीं सर्वान् विषयान्, सर्वाणि पद्यानि जानीमः। तर्हि ज्ञानं लब्ध्वा परं शान्तिमचिरेणाधिगच्छति इति शिक्षायाः मोक्षप्राप्ति उद्देश्यं वदति। तथैव वेदान्तदर्शनं वा वेदान्ततत्त्वं किं वदति? भिद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयः, क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे। भिद्यते हृदयग्रन्थिः, छिद्यन्ते सर्वसंशयाः। ज्ञानप्राप्तेः अनन्तरम् अनेकानि जन्मानि व्यतीत्य प्रभूतं ज्ञानं यदा प्राप्नोति सः मनुष्यः, जनः किं भवति? ज्ञानाभिभूतः भवति, ज्ञानसम्पन्नः भवति।
एवमेव तदनन्तरं किं जायते? सर्वसंशयाः दूरीभूताः जायन्ते। माया, जीवः, जगत्, ईश्वरः, एवं प्रकारेण अन्ये अपि ये विषयाः वर्तन्ते, सर्वान् विषयान् ज्ञात्वा स्वसंशयं निवारयति मनुष्यः। एवं अन्तिमे गत्वा क्षीयन्ते तस्य कर्माणि, तस्य सर्वाणि कर्माणि। कर्माणि, कर्मणः अनेके प्रकारः वर्णितः सन्ति। सर्वाणि कर्माणि, अनैतिक कर्माणि, पाप कर्माणि, बंधनयुक्त कर्माणि क्षीयन्ते, नष्टानि भवन्ति। एवं अंततो गत्वा सः तस्मिन् परावरे, तस्मिन् ब्रह्मणि लीनः भवति, मोक्षं प्राप्नोति। इति अस्माकं भारतीय ज्ञान परंपरायाः, भारतीय ज्ञान प्रणाल्याः, शिक्षायाः पारंपरिकम् उद्देश्यं भवति। पारंपरिकम् उद्देश्यम् अत्र किम्? मोक्ष प्राप्तिः। मनुष्यः मोक्षं प्राप्नोति। अवगतम्? तर्हि एते विषयाः वर्तन्ते। अविद्यया मृत्युं तीर्त्वा विद्यया मृतमश्नुते। एवं सा विद्या या विमुक्तये ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति। इतोपि अन्यानि पद्यानि वर्तन्ते, वयम् अग्रे जानीमः। तर्हि शिक्षायाः उद्देश्यं किम्? पारम्परिकम् उद्देश्यं मोक्षप्राप्तिः। अवगतम्? अस्तु, तर्हि अग्रिमकक्षायां पुनर्मिलामः। भवन्तः स्वाध्यायं कुर्वन्तु, अग्रिमकक्षायां किञ्चित् उपस्थापयन्तु, पुनः वयम् अग्रे पठिष्यामः। अस्तु? ओके, नमो नमः।